अभिवादे अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ मुख्यवार्ताः। लोकसभा निर्वाचनानां तृतीयचरणे प्रायः 40.64% मतदानम् अंकितम्। सर्वाधिकं मतदानम् असमराज्ये, पश्चिमबंगाल, गोवा राज्ययोः अपि 75% मतदानम्। राजस्थाने बाड़मेर लोकसभासनस्य दुधवा खुर्द इत्यत्र अद्य पुनः भवेत् मतदानम्। गोपनीयतायाः विषये शंका आसीत्, अतः निर्वाचन आयोगः पुनर्मतदानाय निर्णयं स्वीकृतवान्। अग्रिमचरणाय नैर्वाचनप्रचारे शीर्षनेतारः संलग्नाः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी तेलंगाना-राज्ये, आन्ध्रप्रदेशे च कुर्यात् प्रचारम्। अमित शाह महाराष्ट्र उत्तरप्रदेशयोः, तत्रैव हैदराबादे प्रियंका गांधी, उत्तरप्रदेशे च अखिलेश यादवः अथ अन्ये नेतारः अपि प्रचारे पूर्णशक्त्या प्रवृत्ताः सन्ति। मायावती स्वीय भ्रातुः पुत्रम् आकाश आनन्दम् उत्तराधिकारिपदात् एवं च राष्ट्रीय संयोजकपदात् अपसारितवती। उक्तं यत् पूर्णपरिपक्वता यदा न आगच्छेत् तावत् दायित्वेन मोचितः अस्ति। भाजपा दलेन, समाजवादी पार्टीति दलेन च मायावती आलोचिता। दिल्ल्युच्च न्यायालये अद्य मनीष सिसोदिया इत्यस्य मुक्तियाचिकायां प्रवर्तन निर्देशालयः केन्द्रीयान्वेषणाभिकरणम् उत्तरिष्यतः। सिसोदिया इत्येषः अवर न्यायालये निर्णयं विरुध्य याचिकां पञ्जीकृतवान् आसीत्। संयुक्तराज्य अमेरिकायाः पूर्वराष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य विरोधे पोर्न स्टार स्टॉर्मी डैनियल इत्येषा साक्षित्वं प्रदत्तवती। तूष्णीं स्थातुं धनदानाय आरोपः तया स्थापितः। इंडियन प्रीमियर लीग इत्येतस्यां प्रतियोगितायाम् अद्य सनराइजर्स हैदराबाद इत्येतस्य दलस्य लखनऊ सुपर जॉयंट्स इत्येतेन दलेन समं सामुख्यं भवेत्। तावत् गतदिवसे क्रीडिते द्वन्द्वे दिल्ली कैपिटल्स इति दलेन राजस्थान रॉयल्स इति दलं 20 धावनाङ्कैः पराभूतमासीत्। अथ वार्ताः विस्तृतीकृताः। लोकसभा निर्वाचनस्य तृतीयचरणाय गतदिवसे मतदानं शान्तिपूर्णरीत्या सम्पन्नम्। अत्रान्तरे आहत्य 64.4% मतदानं समाचरितं गतम्। अत्र सर्वाधिकं 81.61% मतदानम् असमराज्ये समङ्कितं। तत्रैव सर्वाधिकम् अल्पं 57.34% मतदानम् उत्तरप्रदेशे समङ्कितं गतम्। तृतीयचरणे एतस्मिन् असमराज्यस्य 4 अथ उत्तरप्रदेशस्य 10 लोकसभासनेषु मतदानानि अनुष्ठितं गतानि। लोकसभायाः आगामिचरणेभ्यः प्रधानमन्त्री नरेन्द्र मोदी सजवं प्रचारं समाचरति। प्रचारक्रमे प्रधानमन्त्री मोदी अद्य तेलंगाना आन्ध्रप्रदेशराज्ययोः आहत्य 3 जनसभाः अथ एकं मार्गीयं प्रचारमपि कुर्यात्। अत्रान्तरे सर्वादौ प्रधानमन्त्री तेलंगाना राज्यमुपेत्य श्रीराजा राजेश्वर स्वामी मन्दिरे पूजाम् अनुष्ठास्यति। ततः अनन्तरं करीमनगरे निर्वाचनजनसभां सम्बोधयेत्। एतदतिरिच्य सः वारंगलस्थले द्वितीयां जनसभां सम्बोधयेत्। तत्रैव प्रधानमन्त्रिणः तृतीया निर्वाचनपरा सभा आन्ध्रप्रदेशस्य राजंपेटस्थले आयोजयेत्। ततः अनन्तरं च प्रधानमन्त्री विजयवाड़ास्थले मार्गीयप्रचारमपि समाचरेत्। गुजरातस्य सर्वेषु 25 आसनेषु गतदिवसे मतदानम् अभवत्। प्रधानमन्त्री नरेन्द्र मोदी अहमदाबादे स्वीय मताधिकारस्य प्रयोगं कृतवान्। एतस्मिन् अवसरे प्रधानमन्त्रिणा मोदिना सह गृहमन्त्री अमित शाह अपि उपस्थितः आसीत्। मतदानकेन्द्रस्य बहिः प्रधानमन्त्री जनानाम् अभिवादनमपि स्वीकृतवान्। प्रधानमन्त्री नरेन्द्र मोदी महाराष्ट्रस्य अहमदनगरे 26+11 मुम्बै आतङ्क्याक्रमणमालक्ष्य महाराष्ट्रस्य कांग्रेस दलस्य नेतुः वक्तव्यम् आलोचितवान्। स उक्तवान् यत् कांग्रेस दलस्य जनाः आतङ्कवादिनः कसाबस्य पक्षे वदन्ति।
प्रधानमंत्री स्वीये संबोधने कृषकाणां दूरदर्शायामपि कांग्रेस दलम् आलोचितवान्। मोदी ने पिछले 10 वर्षों में सुरक्षा और विकास दोनों की गारंटी दी है। जो समस्याएं कांग्रेस विरासत में छोड़कर गई थी, हमने उनके समाधान दिए हैं। महाराष्ट्र में कांग्रेस ने किसानों को संकट में धकेला, सूखे का संकट गहराता गया। कांग्रेस अपनी लूट में व्यस्त रही। हमने वर्षों से लटके प्रोजेक्ट्स को पूरा करके किसानों की चिंता की। यहां नीलवंडे डैम का काम 1970 में शुरू हुआ था और उस समय डैम की लागत 8 करोड़ थी। आज वो बढ़कर के 5,000 करोड़ रुपए पहुंच गई है। ये पाप इन्होंने किया है। केन्द्रीय गृहमंत्री अमित शाह स्वीय परिवार सदस्यैः सह अहमदाबाद नगरे एकस्मिन् मतदानकेन्द्रे मतदानं कृतवान्। अमित शाह गांधीनगर लोकसभासनात् भाजपा दलस्य प्रत्याशी अस्ति। मैं देश भर के सभी मतदाताओं को और गुजरात के मतदाताओं को भी मन से विनती करना चाहता हूं कि बढ़ चढ़कर लोकतंत्र के इस महोत्सव में हिस्सा ले। मुझे पूरा विश्वास है देश भर में आज जहां जहां मतदान है वो सभी मतदाता और गुजरात के मतदाता एक ऐसी सरकार चुनेंगे जो स्थायित्व भी देगी, सुरक्षा भी देगी, समृद्धि भी देगी, गरीबी से मुक्त भारत बनाएगी। राजस्थानस्य बाड़मेर लोकसभा क्षेत्रे दुधवा खुर्द ग्रामे एकस्मिन् मतदानकेन्द्रे अद्य पुनर्मतदानं भविष्यति। एतदर्थं प्रातः 7:00 मतदानं तत्र समारप्स्यते। ध्येयं यत् बाड़मेरस्थले अप्रैल मासस्य 26 दिनाङ्के द्वितीये चरणे मतदानं समाचरितमासीत्, परं तत्र पश्चात् 50 संख्यायुते मतदानकेन्द्रे गोपनीयता भग्नस्य प्रतिदेवनाः समङ्किताः आसन्। अतः निर्वाचनायोगेन तत्र स्थले पुनः मतदानयोजनस्य प्रस्तावः प्रेषितः आसीत्। एतदनु आयोगेन अद्य तत्र पुनर्मतदानम् आयोज्यते। लोकसभा निर्वाचनमध्ये बहुजन समाज पार्टी इति दलस्य अध्यक्षा अथ उत्तरप्रदेशस्य मुख्यमन्त्रीचरा मायावती इत्येषा बृहत्तमनिर्णयं गृहीतवती। एतदनुसार निजभ्रातुः पुत्रम् आकाशानन्दं नेशनल कोऑर्डिनेटर इति पदात् अपसारितवती। एतेन सममेव बसपा इति दलाध्यक्षा मायावती इत्येषा आकाशानन्दं स्वीयोत्तराधिकारी पदात् अपि तं मुक्तं कृतवती। ध्येयं यत् मायावती इत्यनया एषा सूचना स्वयमेव सामाजिके अन्तर्जालपटले प्रकाशिता। तया एतदपि स्पष्टं कृतं यत् तदीयः भ्राता अथ आकाशस्य पिता आनन्दकुमारः दलस्य गतिविध्यर्थं पूर्ववत् एव कार्यं करिष्यति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः हिमाचलप्रदेशस्य स्वीययात्रायाः चतुर्थे दिवसे अर्थात् मंगलवासरे शिमलास्थिते संकटमोचनमन्दिरे पूजार्चनं कृतवती। सहैव द्रौपदी मुर्मुः परिवारेण सह शिमलायाः तारादेवी मन्दिरं गतवती, यत्र सा मन्दिरे मातुः तारायाः दर्शनं पूजार्चनं च कृतवती। सायंकाले राष्ट्रपतिना मॉल रोड मार्गे बालेभ्यः चॉकलेहं प्रदत्तम्। विदेश मंत्री डॉक्टर एस जयशंकरः दिल्ली विश्वविद्यालयस्य हंसराज महाविद्यालये विकसित भारतं 47,200 इति कार्यक्रमे भागं गृहीतवान्। देशे आंकिकीयक्षेत्रम् आलक्ष्य सः उक्तवान् यत् वयं प्रतिमासं
उपदशार्बुदमितराशेः आङ्किकीयं धनादानप्रदानं कुर्मः। तत्रैव अमेरिकादेश, चीन प्रभृतिदेशाः सुदूरं पृष्ठे सन्ति। At the range, how digitized India has become. We do 10, 11, 12 billion cashless transactions per month. America does 4 billion in a year. China does, I think, maximum 20 billion in a year. People today get, their income tax faster, they get their housing allotments, they get driving licenses. Hamare department, we give passports so much faster. Why? Because we are actually doing digitally based governance. Digital actually has cut down corruption at the service level. भारतेन साम्प्रतं यावत् मालदीव देशात् स्वीयाः 51 सैनिकाः भारतं प्रत्याहूताः। मालदीव देशस्य राष्ट्रपति कार्यालये प्रमुखप्रवक्त्री हिना वलीद इत्येषा प्रकरणेन सम्बद्धानां प्रश्नानाम् उत्तराणि प्रकाशितवती। तया सूचितं यत् सर्वे अपि भारतीयसैनिकाः मे मासस्य 10 दिनाङ्कं यावत् मालदीव देशात् समाह्वयिष्यते। भारतेन समं प्रवर्तमाने राजनयिकविवादमध्ये मालदीव देशस्य विदेशमन्त्री मूसा जमीर इत्येषः भारतयात्रां करिष्यति। मालदीव देशस्य विदेशमन्त्री मूसा जमीर इत्येषः मे मासस्य 9 दिनाङ्के भारतस्य एकदिनात्मिकीं यात्रामुद्दिश्य नवदिल्लीम् आगच्छति। स्वीये यात्रावधौ मूसा मजीर इत्येषः विदेशमन्त्रिणं डॉ एस जयशंकरं मेलिष्यति अथ पारस्परिकहितस्य द्विपक्षीयक्षेत्रीयप्रकरणेषु चर्चां करिष्यति। विदेशमन्त्रालयपक्षतः प्रकाशिते एकस्मिन् वक्तव्ये उक्तमस्ति यत् मालदीवदेशः हिन्दमहासागरक्षेत्रे भारतस्य प्रमुखः सामुद्रिकप्रतिवेशी अस्ति। अथ विदेशमन्त्रिणः जमीर इत्येतस्य यात्रया उभयोः देशयोः मध्ये द्विपक्षीयसहयोगः इतोपि गतिं प्राप्स्यति इति अनुमीयते। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।